नमः। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम्। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम्। भक्त्या वासं स्मरेन् नित्यम् आयुःकामार्थसिद्धये। भक्त्या वासं स्मरेन् नित्यम् आयुःकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रचतुर्थकम्। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम्। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम्। नवमं भालचन्द्रं च दशमं तु विनायकम्। नवमं भालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननम्। एकादशं गणपतिं द्वादश तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नर। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नर। न च विघ्नो भयं तस्य सर्वसिद्धिकरं प्रभु। न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनम्। पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रं सर्भिमास्वै फलं लभेत्। जपेत् गणपति स्तोत्रं सर्विमास्वै फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्रो संशयः। संवत्सरेण सिद्धिं च लभते नात्र संशये। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्या यः समर्पयेत्। अष्टभ्य ब्राह्मणेभ्यश्च लिखितयः समर्पयेत्। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्।